प्रणम्यन्ति स्वामी जी। नारायण। भावी जी, जी स्वामी जी ने। प्रपंचसार इत्यस्य नवमः जी स्वामी जी। नवमोऽध्यायः नवमः पटलः पच्यते स्म अस्मदादिभिः। श्री गुरुभ्यो नमः। नारायण प्रणम्यन्ति ओम नमो नारायण। नारायण। नम्यन्ते स्वामी चरण। एका ध्यानं तु जातं स्वामी चरणः, द्वितीया ध्यानं मध्य। एका ध्यानं तु जातं। वाग्भवस्य अच्छा सर्वादौ अस्य ये अस्मिन् चित्राणि अपि सन्ति। नाभिरथाश्चरणमा हृदयाच्च नाभिं मूर्धनस्तथा हृदयमिक यमुनाक्रमेण बीजैस्त्रिभिर्न्यसतु हस्ततले च सव्यै दक्षाह्वये द्वितयमप्युभयोस्तृतीयम्। अत्र बीजत्रयाणां त्रित्रि कृत्वा न्यासस्थानानि उक्तानि सन्ति। तत्र प्रथमबीजम् ऐम् अत नाभेः आचरणात् हृदय प्रथमं बीजं प्रथमकूटं हृदयात् नाभिः द्वितीयकूटं नाभिः तथा मूर्धनं मूर्धनः हृदयम् इति अमुनाक्रमेण त्रिभिः बीजैः सव्यैः दक्षाह्वये हस्ततले द्वितीयम् अपि उभयोः तृतीयं न्यसतु। ये तद्दिनं पठितम् आसीत् न वा? जी स्वामी चरण। अत्र विवरणं नाभेश्चरणम् इति। अचयस्य विवरणे तु समीचीनं वर्तते। नाभेश्चरणम् इति पीठमूर्तिन्यासा आवाहनादि कराङ्गुलिन्यास व्यापकलिपि श्रीखण्डादिन्यास न्यासानन्तरम् अत्र पीठन्यासे आधारशक्ति मूलप्रकृति अनंत पृथ्वी मूर्ति अमृतार्णव रत्नदीप ये मूलम् आरभ्य सर्वादो भवति आधारशक्ति। आधारशक्तिः अपि त्रिप्रकारा भवति। आदौ कालाग्निरुद्रः मण्डूकाधारः कालाग्निरुद्रः कूर्मः अनन्तः कूर्मः तदनन्तरम् अनन्तः तस्योपरि वराहः। अत्र वराहस्य उल्लेखः नास्ति। क्रमभेदेन क्वचित् वराहः स्वीक्रियते क्वचित् नहि। वराहः नास्ति। अनन्तस्य उपरि अनन्तस्य सहस्रफणेषु कस्मिंश्चित् अन्यतमे फणे पृथिवी वर्तते। पृथिव्याम् अमृतार्णवः अमृतार्णवस्य अभ्यन्तरे अमृतार्णवस्य अभ्यन्तरे भवति रत्नदीप नवरत्नदीप रत्नमण्डपं कल्पतरुः तस्य अभ्यन्तरे श्वेतच्छत्र इत्यादीनां तदनन्तरं ब्रह्मादिकं वरदान्तं दक्षिणकर्ण तत्र अधीतम् अस्माभिः तत्तत् स्थानेषु येषां न्यासादिकं विधेयं न्यासं विधाय तदनन्तरं द्वादशक्ति वामा ज्येष्ठा रौद्री अंबिका और इच्छा ज्ञान क्रिया कुब्जिका पृथ्वी विषग्नि दूतरी सर्वानंदमयी कोणत्रय। अब एवं अस्य सर्वादौ यन्त्रं मनसि निधाय क्व न्यस्तव्यम् इति स्पष्टतरं भविष्यति। नमो नारायण स्वामी पादः। नारायण हरि। नवयोनिचक्रं भवति। अच्छा, ये अस्माभिः तद्दिनं विवरणे किम् अधीतम्? विवरणम् अष्टतमः श्लोकः जातः स्वामी चरण। प्रयोगक्रमदीपिकायां
प्रयोगक्रम दीपिकाय। अष्टतमः जी स्वामी चरण। अष्टमश्लोकः जी नवमपटलस्य अष्टतमः श्लोकः। तो यदि यस्य चित्रम् एकं पार्श्वे ग्रन्थः वर्तते, तस्मिन् चित्रं दत्तं। ये बालाम्बिकायाः त्रिपुरायाः एकसदृशम् एव यन्त्रं भवति। ये नवयोनिचक्रं भवति ईदृशं, ये नवयोनिचक्रं स्पष्टतया अवलोक्यते, दृश्यते तत्र। जी स्वामी चरण। ये नवयोनि यत्न अस्मिन् ये विपरीतं विलोमम् अवलोक्यते, दृश्यते, किन्तु यन्त्रे तु बाधा न। ये नवयोनिचक्रं भवति, अष्टारः मध्ये त्रिकोणम् आहत्य नवयोनि। अत्र नवयोनिचक्रं, तस्य अग्रे दशदलं, तस्य अग्रे ये रेखावलयत्रयम्। एवं श्रीचक्रस्य मध्यमभागः केवलं कूटं न भवति, षोडशदलम् और भूपुरं न भवति, भूपुरः न भवति, और मध्ये दशारद्वय चतुर्दशारः न भवति, अन्यत् सर्वं समानमेव भवति। तो पीठन्यासादिकं विधाय अथान्तरा पादुकान्यासम् आह किं सप्त, किं लिखितं सप्त इत्यादिना, सप्त इत्यादिना। ये भगवद्याः ध्यानम् अत्र अतीव रमणीयं वर्तते। आताम्रार्कायुधाभ्यां कलितशशिकला रञ्जितप्तां त्रिनेत्रां देवीं पूर्णेन्दुवक्त्रां विदितजपपटी पुस्तकाभीत्यभीष्टाम्। अस्य पूर्वं यद् ध्यानम् आगतं तदासीत् भैरवीरूपम्। आरभटी भवति, आरभट्या शशिखण्डमण्डितजटाजूटन्नमुण्डस्रजाम्। अत्र आरभटी भगवत्याः रौद्ररूपं तत्र वर्तते। नमुण्डस्रजां भगवत्याः पूर्वम् एकं रूपम् आगतं न वा? इदानीं सौम्यतरं रूपम्। देवीं पूर्णेन्दुवक्त्रां विथितजपवटी पुस्तकाभीत्यभीष्टां पीनो तुङ्गस्तनार्तां बलिरसितविलग्नामसृक् पङ्कराजत् मुण्डस्रगमण्डिताङ्गी मरुणतरुदुकूलानुलेपाम्। दीक्षां प्राप्य तत्र जटाजूटयुता आसीत्। इदानीं रञ्जितकपालमाला अत्र वर्तते। ये निकृत्य शिरमूर्धजैः निर्मितां सृजं न धारयति। दीक्षां प्राप्य विशिष्टलक्षणयुजः सत्सम्प्रदायाद् गुरोः लब्ध्वा मन्त्रममुं जपेत् सुनियतं तत्त्वार्थलक्षावधि। स्वाद्वक्तैश्च नवैः पलाशकुसुमैः सम्यग् समिद्धेनले मन्त्री भानुसहस्रकं प्रतिहुनेत् अश्वारिसूनैरपि। अश्वारिः करवीरः, तस्य 12 सहस्र जपः भवति, और तदनन्तरं सत्सम्प्रदाय वैदिकादित्यर्थः। ये एतेषां ज्ञानेच्छा क्रिया इति पराणां बीजानां कस्मिंश्चित् ग्रन्थे तन्तरागमे लिखितं यत् भगवान् मन्थानभैरवः यथा तत्र दुग्धं निर्मथ्यते तथैव भगवान् मन्थानभैरवः सम्पूर्णं 18 विद्यास्थानानि निर्मथ्य बीजत्रयम् उद्धृतवान्। तर्हि एव भगवतः मन्थानभैरव इति नाम अभूत्। तो तेन मन्थान तत्र बीजत्रयं न्यसेत्। दीक्षां प्राप्य विशिष्टलक्षणयुजः, तत्र दीक्षाप्रसरणे पूर्वं वा यद् सुमुखः सुन्दरः स्वच्छः ईदृशस्य आचार्यस्य सकाशात् दीक्षामवाप्य यद्वा
अविच्छिन्न परंपरातः अविच्छिन्न परंपरा भवति दक्षिणामूर्ति ऋषि अस्यापि दक्षिणामूर्ति ऋषि देवता दक्षिणा ये बाला मंत्रस्य ऋषिः कः द्वेनिमावाग दक्षिणामूर्ति स्वामी दक्षिणामूर्ति ऋषि दक्षिणा पंक्ति छंदा जी जी पंक्ति छन्दः जी सर तु तत्र बालाम्बायाः परंपरा वर्तते यद्वा श्रीविद्याङ्गत्वेन स्वतन्त्रोपास्तौ तु अनेनैव मन्त्रेण तत्र भेदेन आनन्दभैरव दक्षिणामूर्ति हयग्रीव इति भेदेन सानुस्वारः सविसर्गः और विसर्गानुस्वारपेतः त्रिविधः एवं त्रिप्रकारः सम्प्रदायान्वयः भवति तो प्रायशः इदानीम् आनन्दभैरवसम्प्रदायः दक्षिणामूर्तिसम्प्रदायश्च चलति तो एवं सत्सम्प्रदायाद् गुरोः लब्ध्वा मन्त्रम् अवाप्य जपेद सुनियतस्तत्त्वार्धलक्षावधिः तत्त्वार्धलक्षः 12,00,000 तत्त्वार्धलक्षः भवति 12,00,000 जपस्य जपः भवति नवैः पलाशकुसुमैः सम्यक् समित्थेन तथा यदि 12,00,000 भवति यदि होमतर्पण ब्राह्मण भोजन षडंग उपास्तौ यदि षडंग उपासना पूर्वकं जप्यते जपः होमः तर्पणं मार्जनं दीपदानम् और ब्राह्मण भोजनम् एवं षड्विधं षडंग उपासना पक्षे तु केवलं 12,00,000 परिमितं जप्यते कलौ चतुर्गुणम् इति न्यायेन कति भवति 12,00,000 चतुर्गुणं कति भवति 40,00,000 अष्टचत्वारिंशत् परिमितं तो कलौ यदि होमादिकं न क्रियते तर्हि तस्य द्विगुणं भवति अच्छा परप्रकाशानंदनाथ श्रीपादुकां विमर्शानंदनाथ मोक्षानंदनाथ अमृतानंदनाथ इति भवन्ति दिव्यौघ ये परप्रकाश विमर्श और परम शिव कामेश्वरी अम्बा ये मोक्षानंद कामानंद अमृतानंद दिव्यौघा भवन्ति ईशान तत्पुरुष घो वामदेव सद्यो जात सिद्धौघ सदानंदः सिद्धौघ उत्तमोद भवानंद उत्तमोद भवानंद परमानंद सर्वज्ञानंद शाक्तानंद स्वच्छानंद सिद्धानंद गोविंदानंद शंकरानंद स्वगुरु स्वगुरुः परमगुरुः परमेश्वरगुरुः इति वैदिक संप्रदाय क्रमः सुनियतः ब्रह्मचर्यादिमान् अत्र ब्रह्मचर्यादिमान् किं भवति ब्रह्मचर्यं मधःसुप्ति स्थण्डिलेशयः पयसक्तुपलाशनं पुरुषचर्याङ्ग नियमोपेतः अस्य जपः क्रियते तत्र अस्मदादीनां ग्रन्थे यदा श्रीविद्यारत्नाकरादौ तु पुरुषचरणे ये नियमाः मातङ्गी पुरुषचरणे सन्ति ते सर्वत्र योजनीया इत्यपि लिखितम् तो एवं भविष्यति पुरुषचर्याङ्ग नियमाः भवन्ति पुरुषचर्याङ्ग नियमाः सन्ति मौनं मनवार्थचिन्तनं मंत्रार्थचिन्तनं अपरिग्रह इंद्रिय निग्रह गुरुप्रणतिः प्रातः सुप्रक्षालित इंद्रप्रणतिः सुगन्धामलकस्नानं सुवसनं सुरभिगन्धानुलेपनं सुप्रक्षालित दर्भास्तीर्णासनशयनं पलाश मध्यपत्रालि परिमित पलाशवृक्षस्य मध्यपत्रवर्यं पलाशपत्रालि मध्यपत्रवर्य पलाशपत्रालि परिमितैकवारभोजनं त्रिश्रवणम् एवं पुरुषचर्याङ्ग नियमोपेतः यदि जपः क्रियते तस्य उपरि भविष्यति बालाम्बिकाया यद्वा त्रिपुराम्बिकायाः अनुग्रहः वैदि अनेन शुद्धारि चतुष्कूटान्त जपसम्पूर्णः शुद्धा यस्त्रक्षै बाला शुद्धा भवति त्रिकूटान्ता हकार सकार
ऐङ्कारयुताः मध्ये हकार सकार ककार लकार तदनन्तरं हकार सकार ह्रींकार और अन्ते हकार सकार लकार औंकारः। तो एवं शुद्धा व जपेत और कूटत्रया व कूट चतुष्कूटान्त जपः वा स्यात् तत्त्वलक्षावधि इति पंचकूटस्य तत्त्वार्थलक्षावधि इति षट्कूटाः षट्कूटादैः अवगन्तव्यम्। चतुष्कूटान्तस्य पालाशैर्होमः पलाशवृक्षेभ्यः समितिभिर्होमः क्वचित् पुष्पैः अपि एवं लिख्यते पलाशपुष्पैः। तत्र पलाशपुष्पैर्होमः परमश्चारिजैः अश्वारिजः करवीरः जपा एव जपाकुसुमैः होमः। तदनन्तरं भान्तीति भानवः षट्त्रिंशत्तत्त्वानि चतुर्विंशतितत्त्वानि द्वादशादित्याश्च तत्सहस्रकम् इति तस्य अर्थः। मन्त्री काम्यहोमैषु तत्कामना कामना उचितबीजयोगेन। तत्र विहितपुरस्चरणस्यैव काम्ये नित्यनैमित्तिक काम्यादौ काम्ये विहितपुरस्चरणस्यैव काम्ये अधिकारः भवति। अतएव कामना भेदेन इति पुरस्चर्यायाः अनन्तरं सकामः जपः क्रियते। बोलो। जी स्वामी चरण। अच्छा, न्यसे बीजानि विद्याय ये कः श्लोकः आसीत्? इदानीं तु दशमः श्लोकः वर्तते स्वामी चरण। प्राणाय वाग्भवेन पुनरङ्गन्यासः तु जातः। कामश्च कामदः कान्तः कान्तिः कामाङ्गयेव च कामचारः कामकल्पः कामुकः कामबन्धनः। अभिप्रायान्तरम् आह इतः अग्रे पठ्यताम्। वाग्भवेन विन्यसेत् इत्यत्र विशेषणमेतत्। वाग्भवस्य पुनः पुनरावृत्तित्वेन षट्सु अङ्गेषु स्यात्। अत्र पुरा प्रोक्तम् एकैकस्मिन् बीजे त्रयाणाम् एव आवर्तनं भवति। वाग्भवेपि ज्ञानेच्छा क्रियाशक्तीनां यद्वा ब्रह्मविष्णुरुद्राणाम् और अत्र ब्रह्मविष्णुरुद्राणाम् अपि पूर्ववर्तित्वात् तत्र एतेषाम् आगमः भवति। तद्वद् कामबीजेपि तृतीयानाम् और शक्तिबीजेपि तृतीयानां तत्र व्याप्तिः वर्तते। मूले तद्देवतां विशदधीः स्वच्छमतिः समाहिताः संन्यस्तम् अन्यदेवतां ध्यायेत्। अत्र संन्यस्तम् अन्यदेवताम् अर्थात् तत्र यदानीं यदि भैरव्याः त्रिपुरायाः पुरस्चरणादिकं क्रियते साधनं क्रियते तर्हि अन्यदेवतायाः साधनं न कुर्यात्। यद्वा अन्यदेवतायाः अत्र मुख्य तत्र अङ्गत्वेन पराम्बिकायाः महात्रिपुरसुन्दर्याः अङ्गभूता भवति बालाम्बा, उपाङ्गभूता भवति अन्नपूर्णाम्बा, प्रत्यङ्गभूता भवति अयारूढाम्बा। यदि अङ्गत्वेन क्रियते तत्र मुख्ये समर्पकत्वे तत्र संकल्पादौ एवं पठ्यते श्रीविज्ञाङ्गत्वेन जपे विनियोगः। स्वतन्त्रोपास्तौ तत्र किमपि समाहितः संन्यस्तमन्यदेवतां ध्यायेत्। स्वतन्त्रोपास्तौ अन्यासां देवतानां तत्र अपेक्षा नास्ति। स्वातन्त्र्येणैव तत्र न्यासध्यान यन्त्रादिनिर्माणं क्रियते। तद् अस्य अभिप्रायः किम्? अभिप्रायान्तरम् आह। प्राणायामयि पवित्री कृततनुरता मन्त्री निजाधार राजत् यो निस्थां दिव्यरूपां प्रमुदितमनसा अभ्यर्चये नित्यो अर्चयित्वोपचारैः बद्ध्वासौ योनिमुद्राम् अपि निजगुदलिङ्गान्तरस्थां प्रदीप्तां भूयो द्रव्येस्तु शुक्तैररुणविजुभिरत्यारवेत् बाह्यपूजाम्। तत्र बाह्यपूजायाम् अन्तःपूजां विधाय एव अधिकारः भवति इति अवयुक्ताः। अन्तःपूजां मेढ्रगुदयोरन्तराले तत्र मूलकन्द यदवा मूलाधारः भवति। चतुष्पत्रान्ते चतुष्पत्रस्य मूलाधारस्य पत्रे तस्य अभ्यन्तरे भवति इवकार शकार शकार सकार इति
वंशं संग इति वर्णाक्षराणि भवन्ति चतुर्षु दलेषु तस्य अभ्यन्तरे भवति त्रिकोणं त्रिकोणस्य अभ्यन्तरे भगवतीं कुण्डलिनी रूपेण तत्र प्रसुप्तां ध्यायेत् एवं स्वाभ्यन्तरे मूलाधारे ध्यात्वा तदनन्तरं यन्त्रविग्रहादौ भगवत्याः आवाहनं ध्यानादिकं कुर्यात् इत्यस्य अर्थः बद्धासो योनिमुद्राम् अपि निज आदौ योनिमुद्रां बद्ध्वा योनिमुद्रां प्रदर्श्य और निजगुदलिङ्गान्तरस्तां प्रदीप्तां तदनन्तरं शुद्धैः द्रव्यैः अरुणऋषिभिः इत्यारभ्येत अरुणऋषिभिः तत्र दिव्याः लौहित्यमित्येतस्य सर्वस्य विमर्शः इति भावनोपनिषद रीत्या सर्वं लौहित्यं रक्तवर्णं ध्यायते रक्तवर्णेन दिव्याः पूजना अर्चनादिकं क्रियते पूजनं क्रियते प्राणायामैः पवित्रे कृततनुरिति वेदः प्राणायाम सूचकं सूचनं मूलेन रेचकं पूरकं कृत्वा कुम्भककाले मातृकां प्रतिलोमेन जपत् अकारलक्ष्ये परे सर्वं संहरे इति वर्णरेखाः तत्र वेद प्राणायामः क्रियते पवित्रीकृत मूलेन रेचकं पूरकं कृत्वा मूलेन तत्र वाग्भव कामराज और शक्ति बीजेन रेचनं कृत्वा तदनन्तरं मातृका पक्षेपि ऐङ्कारम् उच्चार्य तदनन्तरं अकारम् आरभ्य जकारपर्यन्तं जकारपर्यन्तं भवति ऐङ्कारः तदनन्तरं क्लीम् इति उच्चार्य झकारम् आरभ्य और क्षकारपर्यन्तं तदनन्तरं सौ अर्थात् तृतीय बीजं शक्तिबीजम् उच्चारयेत् एवमपि वर्णवेदः क्वचित् ग्रन्थान्तरेषु लिखितम् अत्र तु नास्ति एकवारं कामर्त्यादिन्यासः पठ्यते एकादश श्लोक वामादि शक्ति सहितं परिपूज्य पीठ कामः कामदः कान्तः कान्तिः कामाङ्ग एव च कामचारः कामकल्पः तत्रैवं भविष्यति रतियुक्ताय कामाय नमः एवं और रमाकान्तयुक्ताय कामदाय नमः रममाणयुक्ताय कान्त्यै नमः निशाचरयुक्ताय कामाङ्गाय नमः नन्दकयुक्ताय कामचाराय नमः एवं कामः कामदः कान्तः कामचारः कामकल्प कामुकः कामबन्धकः रामवाणो रामरमणी रतिनाथो रतिप्रियः काम और राम रमणी इत्यादि युक्तः कामदेवेन स्वशरीरे न्यासः क्रियते तदनन्तरं नन्दको अच पञ्चबाणो रतिसखः पुष्पधन्वा महाधनुः तो येषां पञ्चबाणानां शोषणद्रावणं मोहन किं भवति मादन ये द्रां द्रीं क्लीं ब्लूं सह ये पंचबाणाः सन्ति येषां बाणानां न्यासः क्रियते रतिसखः कः कामदेवः पुष्पधन्वा महाधनुः भ्रमणो ब्राह्मणश्चैव भ्रममाणो भ्रमस्तथा भ्रान्तश्च भ्रामकश्चात् भ्रान्ताचारो भ्रमावः एवं अस्य कामदेवस्य अविधानानां न्यासः क्रियते मन्मथो मदनश्चैव मातंगी भृङ्गनायकः स्याद्गायको गीतिकर्य नर्तकः क्षीणकस्तथा उन्मत्तो नृत्यजश्चैव विलासो कामवर्धनरति प्रीति कामिनी मोहिनी कमलप्रिया ये प्राप्तं को लिखितम् ये स्वामी चरण ये विवरण लिखी थी स्वामी चरण विवरणे पठ्यताम् उन्मत्तो नृत्यजश्चैव परंतु प्राप्तं न स्वामी चरण अत्र काम षट्कोण मध्ये लिखतु पुनरिमं षट्सु कोण षट्सप्ततितमे पृष्ठे पंचशताधिक षट्सप्ततितमे पृष्ठे यद्वर्तते रतिकामादिन्यासः तदेकवारं निगदेनैव पठ्यते जी न प्राप्तम् जी प्राप्तं स्वामी चरण दृश्यते उन्मत्तो नृत्यजश्चैव विलासी कामवर्धन रतिप्रीति कामिनी च मोहिनी कमलप्रिया विलासिनी कल्पलता श्यामवर्णा शुचिस्मिता विस्मिता चैव लेलिहाना दिगंबरा वामापुरा नित्या कल्याणी मोहनोत्तमा सुरोत्तमा सुलावण्या मालिनी कलहप्रिया एकाक्षी चैव जटिला नीलमालिके
शिखा एकाक्षो चैव जटिला जटिला नीलिमालिके शिखा दन्धा शिखा दग्धा रमा पंचात् ब्राह्मणी चारुलोचना रतिप्रिया पलाशाक्षी गृहिणी विकटापि च मदा रूपधरा माला लादिनी विश्वतोमुखी नंदिनी चरमा कालो कालकंठा चकंदरा मेघश्यामा मदोन्मत्ता लिपिवर्णा सहनसेत् गणपति विधान ये रति और कामदेव न्यासानंतरम गणपति विधानवत तत्र अकारादि वर्णोपेतः मूर्धनि ललाटे चक्षुषी श्रोत्रयोः नासापुटयोः कर्णयुगयोः ओष्ठद्वयोः दन्तयोः और जीवाग्रे कंठे अकारादि वर्णोपेतः गणपति इत्यादि विघ्नेशादि न्यासः एतत् श्रीकवे अस्माभिरधीतम् अत्र यापि 50 गणेशानां न्यासः भवति तदनन्तरं ग्रहन्यासः पठ्यताम् सूर्य सोमो अंगारकश्च बुधा शुक्रो बृहस्पति शनैश्चरश्च राहुश्च केतुश्चैषां शक्तया रेणुका च सुधा धात्री ज्ञान रूपा यशस्विनी शांकरी चैव शक्तिश्च धूम्रा कृष्णा नवक्रमात् स्वरान्तस्था पंचवर्ग ऊष्माणो लक्ष्य एव च हृदयधश्च शिरो नेत्रे द्वये हृदोपरि नसेत् सोवान गिरीव अनभिमुखेष्वेव क्रमात् पादद्वयेऽपि च द्वयेऽपि च अत्र एवम् अस्य योजना स्वयं स्वरान्तस्था स्वराः सूर्यः अकारादिवर्णाः अन्तस्था यरलवाः सोमः क्वन्यसेत् सोमं क्वन्यसेत् शिरः हम शिरसि जी शिरसि अंगारकः पंच अंगारकः अंतस्थाः कवर्गः खम खम गम घम गम अंगारकः नेत्रे नेत्रद्वये बुधः नेत्रद्वये हृदा नेत्र हृदोपरि न्यसेत् और नेत्रद्वये शुक्रः हृदये शुक्रः बृहस्पतिः कंठे ग्रीवायाम् अनाभिमुखेन ग्रीवायां शनैश्चरः नाभौ राहुः मुखे केतुः मूले एवं एतेषां तत्तद्वर्णाक्षराणां समन्वयेन ग्रहन्यासः इदानीं नक्षत्रन्यासः दिशो वर्णा योज्या हरलक्षास्त्वेकशैव बाले नयनो कर्णद्वये नासापुटद्वये कंठे स्कन्दद्वये पश्चात् करयोर्मणिबन्धयोः स्तनयोर्नाभिपूटको नाभि कटयुर्जानुजङ्घापदद्वये तद्वये दिशो वर्णाः कम्भं जी नहीं कम खम अम आम इम इम ओम ओम द्वि द्वि कृत्वा जी ओनम जी अच्छा हलक्षपर्यन्तं भाले तत्र भाले किं भविष्यति अश्विनी जी नयनयो भरणी कृत्तिका जी अश्विनी भरणी कृत्तिका नेत्रयो किं रोहिणी रोहिणी और अपरे वाम दक्षकर्णे मृगशिरा मृगशिरा नासापुटे आर्द्रा पुनर्वसु आर्द्रा पुनर्वसु कंठे अश्लेषा पुष्याश्लेषा पुष्यः दक्षस्कन्धे आश्लेषा कंठे कंधे मघा मघा और पश्चात करयोर मणिबन्धयोः पूर्व फाल्गुनी उत्तर फाल्गुनी सर्वांगी स्तनयोः हस्तचित्र हस्ती चित्रा नाभौ मूल स्वाति नाभौ स्वाति कटिदेशे मूल विशाखा विशाखा नहीं विशाखा हस्तयोः आगच्छति तत् वामहस्ते दक्षहस्ते अनुराधा वामहस्ते विशाखा कटि इत्यस्मिन् स्तनयोः न स्तनयोः नाम एकैकस्मिन् स्तने जी एक मणिबन्धे अपर मणिबन्धे एक स्तने द्वितीय स्तने नाभौ नाभौ मूल और नहीं नाभौ ज्येष्ठा वा ये तो न जानामि स्वामी नाम अच्छा नहीं ये ज्येष्ठायानन्तरं किं भवति मूल मूल जी कटिदेशे मूल उरुयुगले पूर्वाषाढ़ उत्तराषाढ़ उत्तराषाढ़ जानुदये श्रवण धनिष्ठा ज्येष्ठा
जंघा वाम दक्षजंघायां सद्भिषा वाम जंघायां पूर्वाभाद्रपद पूर्वत्र दक्षपादे उत्तराभाद्रपद और वाम पादे रोहिणी रेवती रेवती। हाँ रेवती रेवती। तो एवं नक्षत्र न्यास रोहन जी सो तदनंतरम योगिनी न्यास कामरूपम वाराणसो नैपाल न्यास और जी ये पीठन योगिनी न्यास अस्य दिक् वर्तते अस्य कूटाक्षरं वर्तते डरलकसाः किं वर्तते दरलकसाः डरलकसाः ये अत्र ये योगिन्यः भीषयन्ति योगिन्यः प्रचण्डा भवन्ति जी अत एव ककार इति डरलकसः जी अकारेण काकिनी राकारेण राकिनी लकारेण लाकिनी ककारेण काकिनी लासा का सकारेण साकिनी हकारेण हागिनी यकारेण याकिनी जी रा ला का सा हा या जी ये पंच ततो योगिनी न्यासः अत्र न लिखितम् तदनन्तरं भवति पीठन्यासः कामरूपं वाराणसी नैपालं पौण्ड्रवर्धनम् अत्र अकारादिक्रमेण ये अत्र 50 वर्णाः सन्ति 50 न्यासस्थानानि सन्ति अकारः शिरसि आकारः मुखे दक्षनेत्रे नैपालं वामनेत्रे पौण्ड्रवर्धनं वामकर्णे वरस्थिरं दक्षनेत्रे कान्यकुब्जं वामगण्डे पूर्णशैलम अरुदाचलम दक्षगंडे आम्रातकेश्वरम ऊर्ध्वे और एकाम्र अधस्थः त्रिस्रोतसं कामकूटम भवति वामे कैलासम ऊर्ध्वे ऊर्ध्वदन्तपङ्क्तौ कैलासः और अधःदन्तपङ्क्त्यां भृगुकच्छ और जीवभाग्रे चंद्रपुरम चंद्रपुष्करिणी केदारः जीवभाग्रे चंद्रपुष्करिणी कंठे ग्रीवा कंठे एवं दक्षबाहु ककारः श्रीपीठम एकवीरम कुरुपरे और जालंधरम मणिबंधे मालवम अंगुलिमूले कुलांतकम अंगुल्यग्रे एवं वामे भी चकारेण अट्टहासं विरजं राजगिरिहं महापथं तत्र चवर्गः टवर्गः दक्षजानुनी तत्र कोलागिरी इत्यादिकं पवर्गः वामपादे उज्जैनो तिरात्र हस्तिनापुरम् उड्डीषपुरं दक्षपार्श्वे प्रयागः वामपार्श्वे श्रीशैलं षष्ठीशं पृष्ठे मायापुरं नाभौ और गौरशैलं एवमेव गौरशैलं मलयं श्रीशैलं मेरुः गिरिवरं महेन्द्रं वामनो हिरण्यपुरं महालक्ष्मीपुर उद्यानं छायाचित्रम् इति किमभूत् पीठन्य मातृका योगिनी पीठ ततो नावेः चरणमित्युक्तं तदनन्तरं भवति ये यस्मिन् विवरणकारेण बहु संक्षिप्तं दत्तम् अत्र नाभेः चरणाम्बुजं त्रिखण्डन्यासः अत्र त्रिखण्ड इति पदेन क्वचित् शुद्धमपि वर्तते क्वचित् ये षट्कूटो ये किं पंचकूटमध्यम क्वचित् कूटत्रयं त्रिकूटा एवं तत्तत् संप्रदायभेदेन संहारक्रमेण उक्तम् अत्र मूर्धस्तथा हृदयमित्यादि क्रमेण सर्गिणः पुरा यत् नाभेः चरणपर्यन्तं त्रिखण्डन्यासः तद्भवति संहारक्रमेण अत्र मूर्धम् आरभ्य हृदयपर्यन्तं सृष्टिन्यासः नाभेराचरणम् और मूर्धन आहृदयादानम् इति स्थितिः इति अवबोद्धव्यम् सृष्टिन्यासः संहारन्यासः कथं स्यात् इति एवं रीत्या ज्ञातव्यम् मूलन्यासान्तरम् आह तत्र स्थितिन्यासं सर्वसंहारेषु अपि इति तत्र शाक्ततत्त्वन्यासः द्विप्रकार निष्कीला सकीला निष्कीला ककार लकार रहिता विद्या विषयम् एतत् अकार सकार रकार ऐं सानुस्वारा ऐं भवति निष्कीला तस्मिन्नेव ककार लकारं संयोज्य हसगलरैं हासा काला रैं और एवं भवति सकीलम् शुद्ध विद्या तो बीजानि ग्राह्यानि तत्र केवलम् ऐं ऐं क्लीं सौ इत्यादि बीजाक्षराणि प्रयुज्यन्ते
स्वविलोमेन अपि येषां न्यास उच्यते। अग्रे पठ्यते। पुनरहोरात्र त्रिलिंगा जपा परमात्मा प्रणवन्यासानन्तरम् आवृत्तिन्यासः स इह त्रिविधा तदाह पादजानो गुहेत्यादीनि नाभि हृत्कण्ठेषु आस्य भ्रमस्तकेषु च विभागः मूर्धगुह्यहृत्स्थित्यादिनं दिन्यादमस्तु मूलोक्त एव नवावृत्तिन्यासो नवयोनि वद इति तदुक्तं मूलबीजैः श्रोत्रद्वयचिबुकेषु इत्यादि ततश्चतुर्दशा वृत्तिन्यासः तदुक्तं शिरोपरभागे अपरभागे शिरसः अपरभागे अग्रे शिरोत्तरपृष्ठे दक्षोत्र ब्रह्म भागे दक्षभागे उत्तरब्रह्मरन्ध्रे एवं अपर और उत्तरभागे भागद्वये ब्रह्मरन्ध्रेषु मूलबीजानि स्थाने विन्यसे ऐं शिरसि स्वाहा क्लीं सौः ऐं क्लीं और ब्रह्मरन्ध्रे सौः। स्वामी चरण अत्र पंचकूटे कुत्रचित् व्यञ्जनं वर्तते कुत्रचित् समीक्षणं वर्तते नहीं क्वचित् व्यञ्जनं यत्र वर्तते तत्र पृथक् तत्र विवक्षा यस्य यादृशी दीक्षा स्यात् जी यस्य केवलं त्रिपामन्त्रमात्रस्य दीक्षा स्यात् तस्य एवं यस्य कूटानामपि दीक्षा वर्तते तत्र मध्ये और मध्ये भवति पंचकूटा षट्कूटा वा ये पंचकूट न पंचकूटा क्वचित् भवति त्रिसृषु एव तत्र सकलानां ककार लकार विभेदा निष्कला ककार लकार रहिता जी तो एवं त्रिप्रकाराः ये त्रिपुरा विद्या भवति। तो सनद्वय नाभि प्रपद द्वयाधारेषु जानद्वय स्वादिष्ठानेषु कटिद्वय जठरेषु पार्श्वद्वय हृदयसु स्तनद्वय कंठेषु अंशद्वय आस्येषु श्रोत्रद्वय मस्तकेषु नेत्रद्वय भूमध्येषु विन्यसेत् इत्यर्थः। तदनन्तरं शृङ्खलान्यासः। केशान्ते चिबुके वक्ते वक्ते कंठे जैबुके चिबुके हृदये कंठे कंठे नाभौ तथा हृदि हृदि गुह्ये तथा नाभौ नाभौ गुह्ये च मूलके मूलबीजत्रयं नसेत्। तो अत्र एवं क्रमः भवति प्रथमे नाभौ द्वितीयबीजं चिबुके तृतीयं वक्त्रे प्रथमः वक्त्रे द्वितीयं कंठे तृतीयं चिबुके प्रथमः चिबुके द्वितीयः हृदये तृतीयबीजं कंठे एवं बीजत्रयाणाम् अमृतेश्वर्यादिन्यासः। हस्रौमिति रत्यादिन्यासम् आह हस्रैम् इति हस्रैम् इति मूर्तिन्यासम् आह मूर्तय इति सुप्रतिपत्त्यर्थं मंत्र प्रयोगं दर्शयति हस्रौम् इति पुनरंगानि विन्यसेत् आवरणभूतान्य अभिप्रेतानि वक्ष्यति च तेनैव चांगानि त्वि इत्यादि मूर्तिन्यासवद इति मूर्धस्यान् एव स्थानानि सुभगादिन्यास इति ललाट भ्रूमध्य लंबिका गल हृदय नाभि लिंग मूल मूलाधार आरण्यष्टाधाराणि विन्यसेत् अनेन संबंधः बीज पंचकं च प्रत्येकं संयोजनीयं यथा ऐं क्लीं ग्लौं स्त्रीं सः सुभगायै नमः इत्यादि। ग्लूं स्क्रीं सह दि- इति सुभगायै नमः। इत्यादि अग्रे पठाएं आवरणान्तर सद्भावे केषामप्यनया दिशा न्यासः स्यात्। केषामपि तत्र सम्प्रदायक्रमभेदेन अनया दिशा आवरणान्तर सद्भावे केषामपि अनया दिशा न्यासः स्यात्। तदुक्तं यथा मूलाधारादि अष्टाधारेषु इति त्यक्ताधाराणामेव वैलोम्येन ग्रहणम्। तत्र भूषणन्यासं विधाय यदुक्तं हृल्लिका किरीट मुकुट किरीट केयूर इत्यादि भवति। भूषणन्यासं तदनन्तरम् आयुधन्यासम् एवं भूषणन्यासम् अग्रे वक्ष्यति शिरोलला इत्यादि पृष्ठेषु पाणिपृष्ठे गृह्यते कटकद्वयमप्येव भूषणन्यासानन्तरम् आयुधन्यासोऽपि कार्यं तदुक्तं वृतजपवटीति इत्यादिकम्।
अत्र जपवटी इति अत्र आयुधन्यासः तत्र पञ्चबाणानाम् और धनुः इति इस्य न्यासः न भवति, किन्तु पुस्तक जपवटी पुस्तकयो यद्वा अभय पुस्तकं वाम ऊर्ध्वहस्ते पुस्तकं जपवटी माणिक्या अक्षमाला दक्षिण उपरि हस्ते वामोपरि हस्ते पुस्तकम् और अभीतिः उभयो यदि भगवत्याः वर अभीति पुस्तक जपवटी अर्थात जपमालिका इत्येव आयुधानि भवन्ति येषामेव तत्र न्यासः अभिप्रेतम् यदा अग्रे स्वः ध्येष्यामः किञ्चित् शिवार्गमणिदीपिका अवलोक्यते ये न सन्ति किं शिवं मणिजी शिवं मणि त्रिपाठी त्वया शक्यते अस्य अत्र ये प्रदर्शयितुं PDF इत्यस्य इति समावेष्टुं शक्यते बॉबी भट्ट जी जी रामेचलना प्रियताम् अस्य PDF उपरि यतो हि सर्वेभ्यः सुकरतया अस्य भोगनं स्यात् इतरानुपपत्त्यधिकरणम् अस्माभिरधीतं किन्तु तदशिष्टमासीत् इतरः अर्थात् प्रजापति ये आनंद जगत कारणम इत्यादिना ब्रह्मा प्रजापति शब्दवाच्यः परमेश्वरः एव न तु हिरण्यगर्भः ये समावेष्टुं न शक्यं भवतः क्रियते सामग्र्या अद्य भेदप्रदेशात् अस्य शिवार्गमणिदीपिका वर्तते ततो हिरण्यगर्भ एव जगत्प्रसूति हेतुत्वादिना प्रतिपाद्यता इति प्राप्ते ब्रूमः परमेश्वरादितरो भिन्नो हिरण्यगर्भो अत्र न प्रतिपाद्यः ये सूत्रार्थः अत्र भवति इतरस्य अनुपपत्तिः तैत्तिरीयोपनिषदि आत्मा वा इदमेक एवाग्रे आसीत् इत्यादिना परमेश्वरं प्रस्तुत्य सो अद्भ्यः एकैकं प्रस्तुत्य सो अद्भ्यः समुद्धृत्यामूर्छयत् न इदो उपरि गृह्यताम् सप्तदशमः सूत्रम् जगत्प्रसूति न जो बहु अग्रे आगतः सप्तदशमः इतरोनुपपत्तेः इतरानुपपत्स्यधिकरणम् यह स्वामीचरण आगतः अच्छा यह अच्छा अस्य शिवार्गमणिदीपिका यतः प्रसूता जगतः प्रसूति एक अस्य किञ्चिदग्रे क्रियताम् ओनोपरि तस्मात् इतः इतः एव अत्र सिद्धस्य हिरण्यगर्भस्य अवान्तरसिद्धधर्मो किं च तत्प्रतिपादन प्रदेशान्तरोपसंहारात् च कृतः अभ्यः सम्भूतो हिरण्यगर्भः इति अष्टौ अभ्यः संवृतः अभ्यः ये दाता प्रश्नादिराजः
यतः प्रसृता जगतप्रसूति तथ्यते तस्मिन् अनुपपत्तिरिति जगतप्रसवधर्मिणी पराशक्तिरिः जगतप्रसूति सा परमेश्वरस्य नित्य अनपायिनी प्रभा इति तस्याः प्रपञ्चमहावृक्षाङ्कुरतया उन्मेषरूपा प्रसूतिः प्रज्ञा च तस्मात् प्रसृता पुराणी इत्युक्तप्रकारा परमेश्वरात् एव सम्भवति। अत्र अस्मिन् इतरानुपपत्ति इतरः नाम जीवः हिरण्यगर्भः वा हिरण्यगर्भस्य जीवस्य च व्यावर्तनम् अनेन सूत्रेण क्रियते। तदेव ब्रह्म परमं कवीनाम् इति असाधारण ब्रह्म शब्दार्थत्वोक्त्या व्यज्यमानं त्रिविधपरिच्छेदराहित्यं त्रिविधपरिच्छेदं देशतः कालतः वस्तुतः वा परिच्छेदराहित्य रूप तदर्थपौष्कल्यं तत्रैव सम्भवति। तदेव भूतं तदुभप्यमाहु इदमिति सामान्येन भूतभाविवर्तमान सकलकल्पानुयायी सर्वप्रपञ्चात्मकत्वम् उच्यमानम् अपि तत्रैव सम्भवति। तत्र परमेश्वरे न तु हिरण्यगर्भे जीवेव। तत्र पुरुषसूक्ते विवर्तते पुरुषै वेदकं सर्वं यद्भूतं यज भाव्यं मा उदामृतत्तस्येषानो यदन्येन तिरोह। अन्यत्रापि अधर्वण तत्र मण्डूक्य प्रोक्तं यच्चान्यत्र कालातीतं तदप्योङ्कार एव भूतं भविष्यति इति सर्वम् ओङ्कारमेव ओङ्कार एव यच्चान्यत्र कालातीतं तदप्योङ्कार एव। अत्र उच्यते हिरण्यगर्भसम्भूतेः हिरण्यगर्भः समवर्तताग्रे इति अत्रापि प्रजापतिर्वै हिरण्यगर्भः। हिरण्यगर्भः इत्यनेन हिरण्यगर्भः तत्र ब्रह्मा कार्यब्रह्मणः अत्र प्रसङ्गः नास्ति। हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेको आसीत् इत्यत्र हिरण्यगर्भ इति पदेन परमेश्वर एव विप्रेतः न तु हिरण्यगर्भः जीवः यद्वा महत्तत्वम्। प्रजापति शब्दो हिरण्यगर्भ परः एकवचनान्तो हि प्रजापति शब्दो हिरण्यगर्भ परः न तु दक्ष काश्यपादि परः। अत्र प्रजापति शब्दः प्रजापतिश्चरति गर्भे अंतरजायमानो वा तत्र प्रजापति इति पदेन किं प्रजापतिः एकवचन शब्द अपि परमेश्वर परः। तत्र दक्ष प्रजापति इत्यादिषु अपि प्रजापति तत्र भवति गौणरीत्या प्रजापति भवति। प्रजानां तत्र मानवादि पुलह भृगु पुलह क्रतु भृगु अंगिरा और किमति जमदग्निः भरद्वाजः वसिष्ठः तत्र सृष्ट्वाग्रे प्रजापतीन् मरीच्यादीन् सृष्ट्वाग्रे प्रजापतीन्। अत्र प्रजापति शब्दः यत्र बहुवचनं तत्र एतेषामेव मरीचि अंगिरा पुलह क्रतु भृगु इत्यादीनाम् एव अत्र ग्रहणं भवति प्रजापतिपदे। किन्तु एकवचनान्तो प्रजापति शब्दः हिरण्यगर्भपरः न तु दक्षकश्यपादिपरः तद्ब्रह्मेति तु विभूतिकत्वपरं तस्मिन् उपपद्यते। एतानि उक्तानि सर्वाणि जगत्प्रसूतिहेतुत्वादीनि हिरण्यगर्भे न उपपद्यन्त इत्यर्थः। जी स्वामी। हिरण्यगर्भः हि नाम कार्यब्रह्म तस्य जगत् कारणत्वं व्याव्रियते जीवानां वा ये समष्टि जीवपक्षे और अत्र जीवस्य तु पूर्वमेव निरस्तं कर्तु भोक्तु सुखित्व दुःखित्व संसारिणः जीवस्य तत्र किम् आनन्दमयत्वं न सिद्ध्यति। अतएव जीवस्य जगत्कारणत्वं तु नैव भवति हिरण्यगर्भस्यापि न भवति। वेदांत प्रक्रियासु यत्र हिरण्यगर्भः एकः मुख्यजीवः मन्यते अन्ये चिदाभासाः यद्वा जीवाभासाः मन्यन्ते तत्रापि तेषाम् आभासस्य तु जगत्कारणत्वं न सिद्ध्यति। तद्वत् हिरण्यगर्भस्यापि जगत्कारणत्वं न सिद्ध्यति किन्तु प्रजापतेः अर्थात् परमेश्वरस्यैव जगत्कारणत्वम्। परात्परम् इत्यादिकम् अपि आपेक्षकत्वात् इत्यादिना योजयितुं महाशक्यम् इत्यनेनाह यतः प्रसूता जगतः प्रसूति यस्य जगत्प्रसूति हेतुत्वादिकमुक्तं यतः परं प्रकृष्टं च
यतो अन्यत् पृथक्भूतं यतो अणीयः सूक्ष्मतरं च वस्तु नास्ति इति उक्तम्। अणीयः यः भी देखो कि पुरा एक बारम अनीयरः यत्र इयसुन् प्रत्ययस्य रहस्यं पुरा एक वारं तत्र विशदीकृतं मने शिवार्कमुनिजीविताकारेण यदि इयसुन् तत्र अणोरणीयान् तत्र अन्यत् सूक्ष्मतरत्वाभावात् बौद्धप्रतियोगित्वाभावात् इयसुन् प्रत्ययः। यथा किं तत्र किं वर्तते बालाग्रशतभागस्य तस्य भागस्य किं वर्तते इदानीं न स्फुरति बालाग्रशतभागस्य शतधा कल्पितस्य वो क्या है तत्व जीवैत क्या है बालाग्र शतधा कल्पितस्य एवमेव अत्याचार तत्र अणीयस्तुं यत् तत्र प्रतिपादितं तत् अणीयस्तुं यावत्तु बालाग्रशतिभागस्य तस्य भागस्य तस्य भागस्य भागशः इति कृत्वा तत्र अणीयत्वं यावत् बोधगम्य अणीयत्वप्रतियोगित्वेन अत्र प्रतियोगित्वार्थम् अत्र इयसुन् प्रत्ययः प्रयुक्तम् इति वदति किं नाम अप्पय्यदीक्षितः। प्रकृष्टं पृथग्भूतं यतो यः सूक्ष्मतरं च वस्तु नास्ति इत्युक्तम्। अस्मात् सूक्ष्मतरं नास्ति तस्मात् परं किमपि अधिकम् अपि नास्ति। अणोरणीयान् महतो महीयान् अस्माभिः सूक्ष्मतरं बौद्ध प्रतियोगित्वं तत्र महत्त्वमपि बौद्ध एव प्रत्ययः भवति। तत्र प्रत्यक्षादिविषयः बहु सूक्ष्मत्वम् अपि न भवति और बहु महत्त्वं न भवति। तेषां प्रतियोगित्वात् भवति परात्परत्वसापेक्षितं नीयेत। परात्परो ब्रह्म इत्यत्र ततोपि परस्य अनुपदम् एव वर्ण्यमानत्वात् आपेक्षितम् इति उक्तम्। तत्र परात्परः इति ये परात्परतरः तरप् प्रत्ययः किं समीचीनं वर्तते रामसलाई महाभाग। पुरुषात् न परं किंचित् सा काष्ठा सा परागतिः। पुरुष परात् परतरं तत्र परात् परः वरं स्यात् परात् परतरः यतो अत्र समीचीनं न प्रतीयते। परात् परतरो ब्रह्म इत्युक्ते इत्यत्र तु ततोपि परस्य अनुपदमेव वर्ण्यमानत्वात् तदापेक्षिकम् इति युक्तम्। रामसराय जी सन्ति क्वचित् प्रस्थिता वा? जी भवामि संपदा परमन्ते संपदा ये परात् परतरं यत् प्रोक्तं जी परात् परतरः अस्मिन् ये तरप्रत्ययः वर्तते परात् परतरो जी संपदा प्रकष्टर्ति तरप्रत्ययः परात् परः परात् इत्यस्मात् परः भवति परात् परः। ततोपि तत्र अग्रेपि किं तरप् तमप् इत्यादि प्रत्ययाः प्रयोक्तुं शक्यन्ते। जी परात् परतरः परतमः इति प्रयुज्यते संपदा उत्तोतत्वम् अतिशयत्वमेव विभज्यते। अच्छा अतिशयत्वे अर्थे जी संपदा जी परात् परतरो ब्रह्म इत्यत्र तु ततोपि परस्य अनुपदमेव वर्ण्यमानत्वात् तदापेक्षितत्वम् इति युक्तम्। नवतप्रादित्येतदपि न स्तुत्यर्थं काल्पनिकं तदक्षरे परमे व्योमन्निति यस्मिन् अविनाशिनी परमे व्योमनि प्रागवस्थानं तमोतीतदेशि इव उच्यते। य एवं विदर्मकास्ते भवन्ति इत्येतत् कल्पभेदेनापि हिरण्यगर्भे न सम्भवति। हिरण्यगर्भेऽपि जगत् कारणत्वं न सम्भवति। तत्र हिरण्यकार्यब्रह्मणः स्वयं कार्यत्वात् तस्य पुनः कारणत्वं स्यादपि चेत्
महदमादयोन्नम असृजन् यदनुग्रहतः तत्र भगवतः एव आपादतः परमेश्वरस्यैव जगज्जन्मादिहेतुत्वं स्वीक्रियते हिरण्यगर्भादीनां न। य एवं विदमृतास्ते भवन्ति यदा चर्मवदाकाशं इति मन्त्रेण शिवविज्ञानं विना मुक्तेर गगनवेष्टनवद असम्भावित वर्णनात् इति। अत्र शिवज्ञानं यदा चर्मवदाकाशं वेष्टयिष्यन्ति मानवाः तदा देवमविज्ञाय दुःखस्यान्तो भविष्यति। आत्यन्तिकपुरुषार्थप्राप्तिः शिवज्ञानेनैव भवति। तो शिवज्ञानं शिवस्य अपरोक्षज्ञानं स्वात्माभेदेन अभ्युपगमपूर्वकमेव आत्मनः नित्यशुद्धबुद्धमुक्तस्वभावस्य अधिगमः भवति। तस्य अभ्युपगमः भवति। मध्यगतैरपि हिरण्यगर्भ इति शङ्कां मध्यगतैरपि बहुप्रमाणैः विरोधे सति उपक्रमोपसंहारैकरूप्य प्रयोजकम् इत्यर्थः। तो उपक्रमोपसंहारयोः ऐक्यं तु नितराम् उपेक्षते। तथा तो ब्रह्म जिज्ञासा इति आरभ्य और क्वचित् जीवे वा हिरण्यगर्भे वा तस्य किम् उपसंहारः न भवितुमर्हति। अतैव द्युतैतुमेव लिङ्गविशेषम् अनुपन्यस्य सामान्येन अनुपत्तेरित्युक्तम्। एवं च उपक्रमोपसंहारगतशब्दौ योगेन परमेश्वरे योजनीयाौ इति अनुपपत्या। य एवं विधर्मतास्ते भवन्ति इति यस्य ज्ञानात् अमृतत्वं मुक्तिः अविधीयते तन्न हिरण्यगर्भे सम्भवति। परमेश्वरस्य हि मुक्तिहेतुत्वम् असाधारणं लिङ्गम्। यदा चर्मदाकाशम् इत्यत्र इति श्रवणात् तदुक्तम् उपक्रमोपसंहारसिद्ध इति तदप्रयोजकम्। अत्र शङ्का क्रियते यदि उपक्रमोपसंहारसिद्ध यदि भवता प्रोक्तं तदप्रयोजकं तस्यत्र प्रसङ्गः नास्ति। अनुपपत्या प्रजापतिविधातृशब्दौ हिरण्यगर्भं विहाय प्रजानां पशूनां पतिं जगद्धारकं परमेश्वरमेव प्रतिपादयतः। अच्छा, परमेश्वरमेव प्रतिपादयतः तच्च तद् अप्रयोजकम्। अत्र उत्पत्ति किम् उत्पत्ति अन्यथापि उपक्रमोपसंहारयोः अत्र भेदः नास्ति। मुण्डके तस्माद् एतद् ब्रह्म नामरूपं वर्णं च जायत तपसा चीयते ब्रह्म ततोऽन्नम् विजायते इति कार्यकारणयोः प्रयुक्तस्य ब्रह्मशब्दस्य एव अत्र विभूतिमतोः प्रयुक्तस्य प्रजापतिशब्दस्य प्रजापतिशब्दस्य अर्थभेदाौ अवश्यं भावेन कस्यचित् अवश्यकल्पनीयो योगः प्राकरणिकलिङ्गानुसारात् विभूतिमति प्रयुक्तस्य कल्प्यते। धातृशब्दस्य सप्तस्तु अम्भस्य पारे इति सूक्तोपसंहारगतौ न भवति। धात्री ये धातृशब्दं ये अम्भस्य पारे नागस्य पृष्ठे केनचित् स्मर्यते। अम्भस्य पारे भुवनस्य नाभौ नागस्य पृष्ठे भुवनस्य नाभौ उपरि अत्र आगतः। तपसा चीयते ब्रह्म ततोऽन्नम् तद् धातृशब्दस्तु अम्भस्य पारे इति सूक्तोपसंहारगतो न भवति। अत्र धातृशब्द अम्भस्य पारे इति सूक्तस्य उपसंहारे धाता पुरस्ताद् यमुदाजाहार तत् धातृशब्दः अम्भस्य पार अस्य सूक्तस्य उपसंहारे शब्दः प्रयुक्तं तदत्र न भवति। पुरुषस्य विद्महे सहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् अदृशाय विद्महे महादेवाय तन्नो रुद्रः प्रचोदयात् इत्येतद् अवसानत्वात् परमात्मविषयसूक्तं। तदनन्तरं रुद्रगायत्री प्रसङ्गागतानां गणेशगायत्र्यादीनां स्नानार्थ दूर्वाधारणादिमन्त्राणां ये क्व वर्तते नारायणोपनिषत् महानारायणोपनिषत्। तो स्नानार्थं दूर्वाधारण स्नान गायत्र्यादीनां गणेशगायत्री वक्रतुण्डाय धीमहि किं वर्तते गणेशगायत्री किं वर्तते भवि वर्तते एकदन्ताय विद्महे वक्रतुण्डाय धीमहि
स्नानार्थं दूर्वाधारणं स्नानं दूर्वा भवति शतमूले शताङ्कुरे दूर्वायाः काण्डात् काण्डात् प्रोहन्ति परुघः परुघस्परि एवं मन्त्रः तत्र महानारायणोपनिषदे अस्ति किञ्चित् भेदः वर्तते धारणादिमन्त्राणां च परमात्मसूक्तान्तरभावाभावात् तो तत्र धातृशब्दस्य यदि धाता हिरण्यगर्भः अर्थः क्रियते चेत् तत्र सूत्रस्य उपसंहारगतः धाता शब्दः अम्भस्यपारिति सूक्तस्य सर्वान्ते यत् धातृपदम् आगच्छति तदत्र सुसङ्गतं नास्ति कथं नास्ति यतोहि तस्य यथा रुद्रगायत्री और तत्पुरुषाय विद्महे गणेशगायत्री दूर्वाधारणादि किं मृत्तिके हनमे पापमे अश्वाक्रान्ते रथाक्रान्ते या शतमूले शताङ्कुरे ध्रुवायाः ग्रहणमन्त्रम् अपि वर्तते तो तेषां सर्वेषां परमार्थसूत्रे अन्तर्भावः न भवति तत्तु केवलं स्नानादि क्रियार्थम् एव हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे यदि याचितम् इत्यादि मन्त्राणां परमात्मसूक्ते अन्तर्भावः न शक्यते तथैव च भट्टभास्करेण सूक्तमर्यादायाः प्रदर्शितत्वात् अस्य नारायणोपनिषद् इत्यस्य उपरि भट्टभास्कर कस्यचित् नारायणभट्टीय टीका वर्तते यद्वा भास्करभट्टस्य टीका वर्तते तत्र सूक्तमर्यादायाः तत्र एवं भवति यत् तस्मिन् सूक्ते स्नानादिषु समर्पकानां मन्त्राणां सूक्ते अन्तर्भावः न किनो कभी बंदर कोई भी हो ऋषभ जी म्यूट की जी म्यूट क्रियते अत्र पाठे विक्षेपः भवति प्रबलत्वात् प्रजापतिश्रुतेः उपक्रमस्थत्वेऽपि तत् एकस्याः प्रत्येकम् अभ्यस्तयोः औपसंहारिकरुद्रमहादेवश्रुत्योः प्रबलत्वात् रुद्रस्य परमेश्वरत्वम् एव सिद्ध्यति सूक्तस्य परमेश्वरपरत्वं सिद्ध्यति तथापि यदि धात्रीश्रुतेरुपसंहारगतत्वम् अभ्युपगम्यते तथापि तस्याः परमेश्वरी यौगिकत्वम् अभ्युपगन्तुं युक्तम् यदि धातृश्रुतिः उपसंहारगतत्वं यदि उपगम्यते तथापि तस्य परमेश्वरी यौगिकत्वम् अभ्युपगन्तुं युक्तं तस्य रूढिः यद्यपि नास्ति तस्य व्युत्पत्तिको अर्थः नास्ति तथापि यौगिको अर्थः तत्र सम्भवति मध्यगत बहुश्रुतिलिङ्गानुसारात् इति भावः तस्य उपक्रमम् आरभ्य उपसंहारपर्यन्तानां बहूनां बहूनां मन्त्राणां लिङ्गानुसारात् अस्य धात्रीश्रुतेः परमेश्वरी यौगिकत्वम् अभ्युपगन्तुं युक्तम् यमन्तः समुद्र इति तु एवं नेतव्यम् समुद्रः पुरुषः तत्र यमन्तः समुद्रः समुद्रो हि पुरुषः समुद्रः पुरुषः नाग्निस्तृप्यति काष्ठानां नापगानां महोदधि इत्युक्तरीत्या तृप्तिराहित्यम् एव समुद्रस्य समुद्रसाम्यात् तात्पर्यभोगसम्पत्तौ अपि सम्यग् उत्प्लुत्य द्रवन्ति असमाद इन्द्रियाणि इति यौगिकार्थसम्भवात् अत्र यौगिके अर्थे तु अस्माकं काचित् बाधा नास्ति मतान्तरस्य तया रीत्यापि मतान्तरे तस्य हिरण्यगर्भः कार्यब्रह्म यद्वा हिरण्यगर्भ इत्यर्थः न लगति यौगिके अर्थे कृते सति एवं सम्यक् सिद्ध्यति तो यौगिको अर्थः भवता कुतस्मात् अधिगतं किं नाम यौगिको अर्थः तद् अस्य कृते ये यौगिको अर्थः समुद्रः पुरुषः अन्ते समुद्रः पुरुषः यमन्तः समुद्रं समुद्र इत्यस्य समुद्रः इत्यस्य यौगिको अर्थः पुरुषः भवति कथं नाग्निस्तृप्यति काष्ठेन नापगानां महोदधि इति रीत्या तृप्तिराहित्येन समुद्रसाम्यात् पर्याप्तभोग्यसम्पत्तौ अपि सम्यग् उत्प्लुत्य द्रवन्ति असमादिन्द्रियाणि द्रावणे इति अस्मात् यौगिको अर्थः
छन्दसि बहुलं छन्दसि व्यत्ययो बहुलं छन्दसि इति कृत्वा समुद्र इत्यस्य पुरुष इत्यपि अर्थः सम्यक् लगति। स एष पुरुषः समुद्रः। ये तत्र ब्राह्मणग्रन्थेषु ये यौगिकानाम् अर्थानां नैरुक्तिकानाम् अर्थानां ब्राह्मणग्रन्थेभ्यः अपि ज्ञायते। तत्र कस्मिन् अर्थे यथा किम् अहल्यायै जारः, तो अहल्यायै जारः इन्द्रः। ये अहल्यायाः जारः इन्द्रः भवति न वा? तो तत्र तैत्तिरीयारण्यके अह दिवा लीयते यस्मिन् इति अहली रात्रिः तां रात्रिं जरयति इति जारः। तो अहल्यायै जारः सूर्यः। तो एवं तत्र वैदिक तत्र वैयाकरणदिशा तो न अर्थः एवं न सिद्ध्यति। तो नैरुक्तिको अर्थः यौगिको अर्थः तद्वत् समुद्र इति पदस्यापि अस्मिन् सूक्ते पुरुष एव अर्थः भवति, न तु हिरण्यगर्भ इत्यादिकं कश्चित् अन्यः अर्थः। अभ्यस्सम्भूतो हिरण्यगर्भः इति उभयत्रापि परमेश्वर एव प्रतिपाद्यः। य ईशेयस्य द्विपदश्चतुष्पदः आदित्यवर्णं तमसः परस्तात् तमसस्तु पारे इत्यादि विश्वेश्वरत्व विश्वातीतत्वलिङ्गात्। ततो अच्छा अग्रे एक किञ्चित् शिवार्गमणिदीपिकाम् अधीत्य विरमिष्यामः। एवं च यमन्तः पुरुषे हृदयादिप्रदेशेषु कवयश्चिन्ता सन्तानमेव तन्तुजालेन पटमिव स्वस्व कवयश्चिन्ता सन्तानेन तन्तुजालेन पटमिव स्वस्वाभिमतरूपविशिष्टं वयन्ति इत्यर्थः। वयति तत्र यमन्तः पुरुषे हृदयादि कवयः। अत्र कवयः इत्यस्य को अर्थः क अर्थात पटमिव वयन्ति इति कवयः। एक कविं पुराणम् अनुशासितारं तत् गीतासु वर्तते, अन्यत्रापि किं वर्तते सपर्यगाच्छुक्रमकायमभ्रणमस्नाविरगुं शुद्धमपापविद्धं कविर्मनीषी परिभू स्वयंभूर् याथा तत्यतो अर्थान् विदधात् शाश्वतीभ्यः समाप्यति। कविदिपदस्य को अर्थः कविः। तो कवयः हृदयादिप्रदेशेषु कवयश्चिन्तासन्तानेन। तत्र चिन्ता अर्थात् वृत्तीनामन्योन्यसंयोगेन तन्तुजालेन पटमिव स्वस्वाभिमतरूपविशिष्टं वयन्ति इति कवयः। एवं सति वयन्ति इत्येतदपि स्वारस्यं लभ्यते। नो चेत् तत्र तन्तुवायेन पटादिनिर्माणादिवत् वयन्ति इति पदं समीचीनं न प्रतीयते। श्रेष्ठ अर्थतः तु वर्तते, किन्तु अस्य ये सुसंगतिः नास्ति। उत्तरनारायणे वेदाहमेतं पुरुषं महान्तम् इति द्वितीय मंत्रः। तत्र श्रूयमाणं तमसः परस्तात् यद्वा तमसस्तु पारे परस्तात् वर्तमानत्वम् अन्योन्यपाय मुक्ति हेतु वेदन विषयत्वं च हिरण्यगर्भे न संभवति इति तस्य शिवपरत्वम् अवश्यं वक्तव्यम्। शोभनम् जी स्वामी चरण। तन्निर्वाहाय च तस्य त्वष्टा विदधद्रूपमेति इति पूर्वमन्त्रे हिरण्यगर्भस्य अन्तर्यामितया प्रस्तुतः परमेश्वर एव एतं पुरुषं वेदाहमेतं पुरुषं महान्तम् एक किंचित आगतः। आज स्वामी जी चरण वंदना प्रणाम स्वामी जी। हाँ जी Swami ji, I'm booking the hotel, so different. I'm checking all the details. It's very close by. So I'm going ahead for booking the nearest either camp. I'm trying first the camps because there are these website booking.com and yatra.com. Each website they are having good uh, camp type. So camp type, suppose I find very close me, shall I go ahead with that? ठीक है स्वामी जी, I am booking all the 3 rooms for 2 because they allow 2 person to stay inside, but that's okay. After that, second, third person can be accommodated. So I'm booking the 3 room, one Swami ji for you, one for parents, and one extra for somebody whoever will accommodate. स्वामी जी
हाँ जी, नारायण। अभ्यः संवृतः पृथिव्यै अभ्यः संभूतो हिरण्य, अच्छा ये जातः हिरण्यगर्भ मध्ये यै ईशेयस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम इति पठ्यते तेन शिवा साधारणं पशुपतित्वं वर्ण्यते। एतावन्तो वै पशवो अत्र ये ब्राह्मणारण्यकग्रन्थेभ्यः अस्य उदाहरणं दीयते। एतावन्तो वै पशवो द्विपदाः चतुष्पदाश्च इति श्रुत्यन्तरदर्शनात्। अत एव श्वेताश्वतरोपनिषदि यो देवानां प्रभवश्चोद्भवश्च विश्वादिगो रुद्रो महर्षि हिरण्यगर्भं पश्यत जायमानं स नो देवस्सुभया स्मृत्या संयुनक्तु इति मन्त्रान्तरं यो देवानामधिपो यस्मिन् लोकाधिश्रिता इति मन्त्रस्य इदमेव उत्तरार्थं पठ्यते। अतस्तत्र श्रुतो हिरण्यगर्भशब्दः परमेश्वरो व्याख्येयः हिरण्यरूपं वीर्यमस्य गर्भ इति व्युत्पत्तेः। न च प्रजापतिर्वै हिरण्यगर्भ इति तद्व्याख्यानाः रूपार्थवाददर्शनात् तस्य कमलासनपरत्वं वक्तव्यम् इति वाच्यम्। तत् पूर्वपक्षः किं प्रजापतिर्वै हिरण्यगर्भः इति तद्व्याख्यानरूप अर्थवाददर्शनात् तस्य कमलासनपरत्वं न वक्तव्यम् इति न वाच्यम्। हिरण्यगर्भः संवृतताग्रि इत्यादि आधारमाधार इति वायव्यात् ये आधार इत्यस्य आगतः आग्नेयकोणात् और ईशान कोण पर्यन्तं ये तत्र घृतस्य अविच्छिन्ना धारा यद्दीयते तत्र प्रदक्षिणक्रमेण नैऋत्यकोणात् कोणपर्यन्तं तस्य आघार इति नाम। तो आघारमाघारयति इति वायव्यपाशौ आघारे मन्त्रविधेः खलु अयमर्थवादः श्रूयते प्रजापतिर्वै हिरण्यगर्भः प्रजापतेर् अनुरूपत्वाय। सतु मंत्र के सतु अमंत्र के प्राजापत्ये पूर्वाधारे न भवति। एवमेव यत्र पूर्वाधारः मंत्रं विना भवति एवमेव किन्तु ऐन्द्रिये मंत्रवत्ति उत्तराधारे तस्मिन् प्रकृतौ मंत्रकार्यस्य नियमादृष्टस्य तत्र नियमः न दृश्यते। कृतत्वेन तदपेक्षितमन्त्रमात्रविधौ लाघवाद अमन्त्रके पूर्वाधारे प्रकृतौ अकृतस्य तस्यापि अत्रैव कल्पनीयतया गौरवादिति स्थापितं दशमेऽध्याये हिरण्यगर्भे पूर्वस्य मंत्रलिंगात् उत्तरस्य या मंत्रार्थत्वात् इति पूर्वोत्तरपक्ष सूत्राभ्याम् स्पष्टम्। अत्र वादिना यत् आशंकितं यत् प्रजापतिर्वै हिरण्यगर्भः अस्य रूप अर्थवाददर्शनात् तस्य कमलार्थपरत्वम् एव अर्थः स्यात्। तदत्र निषिध्य कथं निषिध्यते? आघारमाघारयति अस्मिन् अस्मिन् मंत्रे अस्मिन् विधौ यथा वायव्यपशवाघारे तत्र किं भवति? प्राजापत्ये पूर्वाघारे तत्र मंत्राणां प्रजापतेः न तु अमन्त्रके प्राजापत्ये पूर्वाघारे न भवति। अन्यत्रापि होमे तूष्णीम् एकां प्राजापत्ये मौनेन दीयते। तो तत्र मंत्रविधि यद्यपि न भवति अमन्त्रके पूर्वाघारे प्रकृतावकृतस्य तस्यापि अत्रैव कल्पनीयतया गौरवादिति स्थापितं दशमेऽध्याये हिरण्यगर्भे पूर्वस्य मंत्रलिंगात् उत्तरस्य या मंत्रार्थत्वात् इति पूर्वोत्तरपक्ष सूत्राभ्याम् तजैमिनीय सूत्रेण अपि एवमेव स्थाप्यते। अनेन मंत्रेण विनियोजक श्रुति बलात् द्वितीयाघार देवता यथा ये अनेन मंत्रेण विनियोग श्रुति बलात् द्वितीयाघार देवतायाः इंद्रस्य प्रकाशनं कर्तव्यम् इति तन्निर्वाहाय मंत्रस्य हिरण्यगर्भपदस्य एव तद्व्याख्यान रूप प्रजापतिपदस्यापि इंद्रपरत्वस्य वक्तव्यत्वात् न तद्बलात् मंत्रगत हिरण्यगर्भपदस्य कमलासन परत्व प्रसक्तिः। तो वादिना हिरण्यगर्भं किं हिरण्यगर्भ न किमासीत् प्रजापतिर्वै हिरण्यगर्भ प्रजापतिर्वै हिरण्यगर्भ प्रजापतेरनुरूपत्वाय अस्मिन् मन्त्रे यद् हिरण्यगर्भ कमलासनत्वपरत्व प्रजापतिर्वै हिरण्यगर्भ
अस्मिन् मन्त्रे यत् प्रजापतेः हिरण्यगर्भत्वं यत् तत् हिरण्यगर्भस्य कमलासनपरत्वं यत् स्थापितं तत् निरस्तम्। तत् आधारमाधारयति अस्य मन्त्रस्य अस्य उदाहरणं दत्वा एवं साधितं यत् तत् कमलासनपरत्वं नास्ति। न तावद् मन्त्र तावत् तद्बलात् न तद्बलात् मन्त्रगतहिरण्यगर्भपदस्य कमलासनपरत्व प्रसक्तिः। श्रवणम्। जी ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थाभासिने। मैम विनती स्वामी Karan. Now, it's the yes.